सतीशा महाभागा सतीशा जी रसामचरण जी ग्रन्थः अद्य दर्शितव्यः। अच्छा जी जी आगतम् स्वामीचरण राजभिनसपाद भूदेव क्रिया मोद योगी राजयोग विनोद
कह रहा था ना, फाइनल से मिला। Raja Vinu, Raja Vinu Tapada, Bhude, Raja Vinu Tapada, Bhudeva Kriya Moda. Raja Vinu, Raja Vinu Tapada, Bhudeva Kriya Moda. Raja Vinu Tapada, Bhudeva Kriya Moda. Raja Vinu Tapada, Raja Vinu Tapada, Bhudeva Kriya Moda. Yogi Raja Yoga Veer, Yukta Mano, Yukta Moda. Raja Vinu Tapada, Bhudeva Kriya Moda. Yogi Raja Yoga Veer, Yukta Mano, Yukta Vinoda. Guru Gogata Jaya Shubham Pati Ratipati Pati Chitipati Chitipati Pashupati Sevita Shri Guru Gogata Jaya Shubham. पुस्तकं अस्ति शिष्यः, दृश्यते? न तावत्। तर्हि किञ्चित् तत्र स्क्रीन् मध्ये पिन् आगतम्। आगतम्। ॐ ब्रह्माण्डपिपीलिकान्ततनुवृत्सूचिरं स्फुटं जाग्रत्स्वप्नसुषुप्तिभासकतया शक्तिधरया दीयते। सा देवी जगदम्बिका भगवती श्रीराजराजेश्वरी विद्या करुणानिधि शुभकरी भूयात् सदा श्रेयसे। ध्वनि आयाति न वा? जी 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 शेष आयाति। ये प्रागुक्ताः चतस्रः शक्तयो नित्यत्व विभुत्वाभ्यां देशकालपरिच्छेद्यतया अक्रमापि षडध्वरूपैर्जृम्भिताः क्रमपदं भवन्ति। परा परा अपरा औत्तालकर्षिणी इति चतुर्धा शक्तयः कोलाहल आयाति। चतुर्प्रकारा शक्तयः यत् अस्माभिः मीमांसितं आसामेव शक्तीनां क्रमेण यथार्थ क्रमम् अवलम्ब्य आसामेव शक्तीनां षडध्वकर्तृत्वम् अस्मिन् अग्रिमे श्लोके ज्ञापयिष्यति। त्वन्मुखं त्रिपथनेत्रिभामकं शक्तिवृन्दमिह तुर्यथागमं हितु जातं द्वादशक्रमपदं पदादिभिर्जृम्भितं माइक हम बंद म्यूट करोगे मध्य।
क्या अस्माभिः रमणनि सा सनिध मग सनिध मग यः अस्माभिः मीमांसितं यत् परा परापरा अपरा और कालकर्षिणी इति चतुष्शक्तीनां शक्तिचतुष्टयस्य क्रमेण तु अक्रमेण क्रमेण षडध्वकर्तृत्वं भवति तत् इदानीं मीमांस्यते। किं रेकॉर्ड चलति बालकः वा अभ्यस्यते? बालकः सङ्गीताभ्यासं करोति। अच्छा अहं मैक् म्यूट् कृत्वा स्थापयामि मध्ये। अस्तु। जी सूचना पुस्तकं दृश्यते। पुस्तकं आगतं विजृम्भितं जगति चतुस्त्रिकैः चतुस्त्रिकैः अर्थात द्वादशधा परिणताः शक्तयः सन्ति। त्रयाणां पथां समाहारस्त्रिपदकं मानमेयमिति लक्षणं नेत्रं यस्याः सा तथा भूता तत्सम्बोधनम्। अच्छा एवं द्वादश भवन्ति द्वादशशक्तीनां किञ्चित् अग्रे अग्रे क्रियतां प्रत्येकं भेदविजृम्भितं द्वादशशक्तयः भवन्ति। आभिः षडध्वात्मकं प्रपञ्चं चतुर्थे आनिके शाक्तोपाय प्रकरण इति तथैव द्रष्टव्यम्। अतः साम्प्रतम् इडा पिंगला सुषुम्ना नाड़ी रूप धामत्रयगता सोम सूर्य दहना मानमेय मिति रूपा पराशक्ति त्रीणि नेत्राणि भवन्ति। किंचेते आगमोक्तेन द्वादश राशि राजिचक्र विधानेन राशिराजिचक्र विधानेन भेदितैः षोडशभिः स्वरैः शिवरूपैर्यथास्थानं संसृष्टैर्लक्षिताः उपलक्षिताः सहिताः इति यावत् ते व्यञ्जनरूपाः पयोधिकल्पायाः शक्तेर्विप्रुषाः तद्रूपा मानमेयमिति रूपस्य सोमसूर्यधनात्मकस्य विश्वस्य स्वरव्यञ्जनरूप सामरस्यापन्न शिवशक्तियोगप्रभवत्वादि इत्यागम संप्रदायम् अनुसृत्य अंबिकां स्तौति। मानमेयमिति नेत्रलक्षणाः सोमसूर्यदहनास्त्रिधामगाः राशिराजि विधिभञ्जितैश्वरैः लक्षितास्तव हि विप्रुषोऽम्बिके। अस्य सरलः अर्थः भविष्यति यत् सोमसूर्यदहन इत्यादि त्रिधामगा मानमेय मानमेय इति त्रिनेत्राणां राशिराजिविधिभञ्जितैः स्वरैः अर्थात् स्वरैः ये षण्डवर्जितैः स्वरैः द्वादशभिः ये तव विप्रुषो अम्बिके स्वरैः लक्षितास्तव हि विप्रुषो अम्बिके। तव विप्रुषः आदौ यत् सीकर इति प्रोक्तं तमेव इदानीं तव विप्रुषः तव सीकराणां तव उपरि क्रियते।
इदानीं शरीरे द्वयतत्त्वोपलब्ध्याधारात् मूलाधारचक्रात् उदयमानोऽपि स्वरो दुर्भेदम् अनाहतचक्रं प्राप्य तत्र विषयबोधो भयरूपतया उपलभ्यते। यतो दृग्रूपायाः संविदो मूलाधारस्थिताया विमर्शो वेदान्तिभिर्विवर्त इति व्यवह्रियते इति यः अस्माभिः पठितमेव, यः पठितमासीत्। आहतेत् इतर दुरुत्तराश्रयस्त्वत्पदादुदयते शिवात्मिके अद्वयाद् विषयचित् प्रधातनुर्दृग्विमर्श इह वाचकः परः अनाहता इह शरीरे आहतेतर उरुत्तराश्रय आहतेतर नाहतचक्रम उत्तरम दुर्भेदम आश्रय उपलब्धिस्थानम यस्य स तथा भूतं दृग्विमर्शो दृशा ये आहतेतर इति स्पष्टम् अस्य अन्वयः स्पष्टतया भवति किम्? हे शिवात्मिके आहतेतर इति आहतेतर उपरि अस्यापि उपरि अस्यापि उपरि 38 39 पर्यन्तं यादीतम् उपरि क्रियताम् 39तमः श्लोकः विचार्यते। अम्बधाम करण प्रयत्न जो वैखर स्फुरति शब्द आहतः। इदानीं धामकरण प्रयत्नजः वैखर स्फुरति शब्द आहतः। आहतः शब्दः यत् मूलाधारात् स्फुरन्ति मध्यमा स्वादिष्टान मणिपूरकादौ मध्यमा पश्यन्ति दशां प्राप्य आहत अनाहत चक्रात् उपरि गत्वा आहतः शब्दः वैखरः स्फुरति। अर्थात् वैखरः परश्रोत्रगम्याः वैखरश्रोत्रेण स्फुटं गृह्यमाणः शब्दः स्फुरति। मानसः पुनरसौ अनाहतो वासितस्तदुपलक्ष्य उत्तरः। अग्रे षष्ठवर्जं महिमद्युते कलाः ये षण्ढ वर्तते। पाठ शुद्धः पाठः षण्ढः वर्ज्याणाम् इति वर्ज्यं षण्ढवर्ज्य महिमद्युते कलाः सर्गबिन्दुरहिताश्च येषु वे सर्व एव शशिनः कला शिवे योनयो विधृत तत्स्वराः। अतो षष्ठवर्जं षण्ढवर्जं क्लीवस्वरान् विहाय अहिमद्युते सूर्यस्य कलाः सौराः स्वराः 12 इति यावत् निष्पद्यन्ते। सर्वेव शशिनः कलाः शिवे आहत्य तु षोडशकलाः चन्द्रमसः भवन्त्येव। योनयो विधृतबीजतत्स्वराः ये औ इति द्वौ ये विसर्गबिन्दुरहिताः सर्गो विसर्गरहिताः विसर्गसहितः योनयो विधृतबीजतत्स्वराः बीजयोनि विधि भेद भेदिता बीजयोनि विधि भेद भेदिता मातृका सुकृत मातृ लक्षणा
शक्तिरम्ब भवति क्रियामयी तत्तनुर्जयति पारमेश्वरी। इदानीं भगवत्याः वर्णात्मकं विग्रहं स्तौति, यत् सूर्यस्य या षण्डवर्जा कला भवन्ति, चन्द्रस्य कलाः सर्वविधा भवन्ति, सर्वाप्याहत्य चान्द्रकलाः भवन्ति। सण्ड पदस्य को अर्थः कस्य भगवन्? सण्ड सण्ड षण्डः रीरि लीलि इति चतुर्णां षण्ड इति संज्ञा भवति। अच्छा स्वराणां तान् विहाय षोडशस्वरा भवन्ति, तान् आदाय षोडशस्वरा भवन्ति। तान् विहाय भवन्ति सौर्यः कलाः और तान् आदाय भवन्ति सौम्याः कलाः। तो आप पश्चात् दशकलाः भवन्ति। सर्वे विशेषणकलाशिवे योनयो विदित बीज तत्स्वराः एयौ इति द्वौ तयोरभिरस्तत्वम् अभ्युपगमात् ये सर्गसम्बन्धरहिताः सर्गो विसर्गरहिताः उपरि क्रियतां स्वरः अह इति बिन्दुश्च बिन्दुसहितः स्वरः अम् इति तद्रहिताः सर्वे एव शशिनः कलाः चान्द्राः स्वराः आ इ उ इति त्रयो दीर्घाः ए औ इति च द्वौ तयोरपि द्विमात्रत्वेन दीर्घत्वाभ्युपगमात् किंच ये विदित बीज तत्स्वरा विधृता लक्षण क्रिया मय शक्ति निर्माणे साहाय्यत्वेन स्वीकृताः स्वबीजभूताः ते प्रागुक्ता षण्डरहिता सर्गबिन्दुरहिता स्वरा एते यैः ते तथोक्ता योनयो भूतयोनो व्यञ्जनानि तेषां बीजानां स्वराणां योनीनां च व्यञ्जनानां विभेदेन क्रियाभेदेन भेदिता या मातृका वर्णमातृका या सुकृत मातृलक्षणा सुष्ठुकृता मातृलक्षणा मातृरूपा शक्तिर्यया सा तथोक्ता क्रियामयी शक्तिर्भवति। एतावता अधिगतम्। सा किं भवति? क्रियाशक्तिर्भवति। सा तथोक्त्या क्रियामयी शक्तिर्भवति या सा हे अम्ब पारमेश्वरी परमेश्वर शक्ति रूपा परमेश्वर्य संपन्ना तद्रूपा जयति इति योजना इति इस्य अन्वयः स्यात्। पदयोजना अन्वयः वा एवं भवति। अत्र रीरि लिलि इति वर्णचतुष्टय छन्दत्वम् उक्तं तन्त्रसारे तृतीयानके उपरि क्रियताम्। एतावता स्पष्टम् अस्ति। अथाधुना परशक्तिसमुत्थबिन्दुरूपायाम्बायाः स्वकार्यनादबिन्दुबीजरूपपराभेदेन त्रैविध्यं श्रवणगोचरस्य च बुद्धिलक्षणस्य नादस्य कारणत्वेन शब्दार्थोभयात्मक जगन्यात्मक नादबिन्दुबीजानां पूर्वोत्तरं कारणं पूर्वापेक्षया उत्तरोत्तरस्य कारणम् उच्यते। ओहो, अत्र किमो गायनं भवति अत्र। ओहो, किं जातं श्रीचरण? यस्य नेपथ्ये काचित् अच्छा विचित्रा ध्वनिः समायाति। इदानीमपि न पश्यामि। तेषां षण्डवर्जानां
सतीश जी, आवाज नहीं आ रही। स्वामी चरण आम ये कोऽपि बहुत क्लेशः आकर्षित दोनों दानी कैसे कैसा हो जाता है। विलम्ब कर रहा हूँ। अभी पुस्तक दिख रहा है क्या रामचलाई जी? ऐसा पुस्तक दिख रहा है क्या अभी? पुस्तक सर, हाँ दिख रहा है। आप पहले में जो ये ऊपर ऊपर स्वामी जी की फोटो आ रही है, आपकी पुस्तक आ रही है। हाँ सर, आ रही है ना? वो हाँ, पुस्तक हम पढ़ नहीं सकते हैं, मेरे पास श्लोक हैं केवल। वो नहीं नहीं, ये पढ़ने में दिख रहा है ना स्क्रीन में? स्क्रीन में दिख रहा है सर, दिख रहा है। ठीक। लेकिन सर क्या है कि वो मुझे पढ़ने में नहीं आ रहा है सर। तुम परे ऐसा करके आ रहा है सर। संख्या कितनी है? तो स्वामी जी का वो खराब हुआ है क्या? आ, आपको लगता है वो नेट की समस्या होगी। हम्म, नेट इतने से समस्या है। आवाज से कुछ आ रही है सर। हाँ वो वही उसी से कुछ प्रश्न कुछ है। कुछ आया तो देखो। बच्चों को कर रहे हैं, ठीक कर रहे हैं। अच्छा, महाराज जी कर रहे हैं। अगर तो जी इदानीं श्रूयते? एको भवति बहु एको भवति। अच्छा एकं उभयत्र लागिन् कृतमस्ति। एकत्र लागौट् कर्तव्यम्। अच्छा अच्छा। इदानीं श्रूयते? जी
स्थानेषु बिंदुरक्षरमयं क्रियामयम्। एको भवति। एकमहं रिमूव् करोमि वा? उभयं वर्तते। एकं करोमि। इदानीं नेपथ्ये काचित् ध्वनिः आगच्छति स्म, अवगता किल? सम्यक् इदं श्रूयते इदानीं। इदानीं ध्वनिः आगच्छति? जी आगच्छति। ध्वनिः श्रूयते? सम्यक् श्रूयते जी शिक्षण। श्रूयते। सतीशा जी, राम साई महाभाग जी स्वामी पद श्रूयते स्वामी पद। श्रूयते। शक्यते ध्वनिः हाँ श्रूयते ये स्पष्टं श्रूयते। हाँ श्रूयते शिक्षण। श्रवणम्। एतावता बीजयोनि विधि भेद भेदिता मातृका सुकृत मातृलक्षणा शक्तिरंब भवति क्रियामयी तत्तनुर्जयति पारमेश्वरी। बीजयोनि विधि इति बीजयोनि इति केषाञ्चित् मते सानुस्वारा योनिः भवति, तद्रहिता बीजयुक्ता विसर्गोपेता योनि बीजं भवति। अच्छा अस्य विस्तरः अत्र नास्ति आवश्यकम्। योनयो भूतयोनयो व्यञ्जनानि तेषां बीजानां स्वराणां योनीनां च व्यञ्जनानां विधिभेदेन क्रियाभेदेन भेदिता या मातृका वर्णमातृका सा सुकृत मातृलक्षणा सुष्ठुकृता मातृलक्षणा मातृरूपा शक्तिर्यया सा तत्त्वता। सा क्रियाशक्तिर्भवति। ततः पुनः क्रियाशक्यन्ते सर्वं कार्यभूतं यावदनुत्तरे प्रवेश्यति तावदेव पूर्वं संवेदनसारतया प्रकाशमात्रत्वेन बिन्दुतया आस्ते अमिति। तत्रैव अनुत्तरस्य विसर्गो जायते अह। प्रकाशमात्रत्वेन बिन्दुतया आस्ते अमिति अनुत्तरस्य विसर्गो जायते अह इति। अथाधुना ये बिन्दुयोनि इत्यस्य शक्तिरंब भवति बीज योनि विधि भेद भेदिता ये त्रिधा भेद भिन्ना मातृका क्रियाशक्तिर्भवति क्रियामयी भवति इति 31 तत्तनुरजयति पारमेश्वरी। सा क्रियामयी तत्तनुः पारमेश्वरी तनुः पारमेश्वरी विग्रहं जयति इति यावतस्य आशयः। बिन्दुरक्षरमयं क्रियामयं यो नियन्त्रयति बुद्धिलक्षणः नाद इष्ट तनुरस्य कारणं त्वं परे त्रितयधर्मरूपिणी। हे पराम्बिका, हे त्रितयधर्मरूपिणी भगवती, बिन्दुरक्षरमयं क्रियामयं यो यः नादः बुद्धिलक्षणः नादः
हे परे बीजरूपे परावाग्रूपे शिवे यस्तव इष्टतनुरिष्टा तनुर्यस्य स यथोक्तो नादो बुद्धिलक्षणो बुद्ध्यैव लक्ष्यमाणः न तु श्रोत्रेण अक्षरमयं शब्दात्मकं क्रियामयं क्रियाशक्त्या समुत्पाद्यम् अर्थात्मकं च जगत् कारणत्वेन नियन्त्रयति नियच्छति नियामको भवति यश्च अस्य नादस्य कारणं बिन्दुः तौ द्वौ संकलय्य परारूपं त्वं त्रितयधर्मरूपिणीं नादबिन्दुपरारूपस्य त्रितय यद्धर्मं रूपं नादबिन्दुत्वं परात्वं चेति तदवती नादबिन्दुपरारूपा त्वमेवासि इत्यस्य आशयः। अस्य सरलः अन्वयः भविष्यति हे परे त्वं बुद्धिलक्षणः नादः तस्य इष्टतनुः तनु बिन्दुरक्षरमयं क्रियामयं च यः बुद्धिलक्षणः नादः बुद्धिलक्षणं नादं नियमयति नियन्त्रयति त्रिदयधर्मिणी सा त्वमेव भवसि त्वमेव पराम्बिका त्रिदयधर्मिणी वर्तते इत्यस्य सरलः अन्वयः। त्रितयधर्मिणी नादबिन्दु नादात्मिका अक्षर रूपिणी नादः बुद्धिलक्षणो बुद्ध्यैव लक्ष्यमाणः न तु श्रोत्रेण सा तत्व संज्ञा चिन्ह मात्रा ये नाद कारणे प्रपंच सारे नाद कारणत्वे प्रोक्तम सा तत्व संज्ञा चिन्ह मात्रा ज्योतिषः सन्निधेस्तथा विचिकीर्षुर्घनीभूता क्वचित् भेद बिंदुताम् कालेन भिद्यमानस्तु सबिन्दुर्भवति त्रिधा स्थूल सूक्ष्म परत्वेन तस्य त्रैविध्यमिष्यते सबिन्दुनाद बीजत्व भेदेन च निगद्यते अतः न बिंदु नाद इष्टतनु बुद्धि लक्षणः नाद इति अस्य उपब्रह्मणं क्रियते। अत्र प्रपञ्चसारस्य प्रमाणं दत्तम्। अथ साम्प्रतं निसरङ्ग शिवचित्पयोनिधि राध्यः स्पन्दः इच्छाशक्तिरूपः प्रथम ऊर्मी द्वितीयः ज्ञानरूपः तृतीयः क्रियाशक्तेः प्राग्जायमानः क्रियाशक्तिस्तु तृतीयो अचिद्विश्वस्य कारणम्। एतदूर्मित्रयं शक्तिरूपायाः शिव समवायिन्याः अम्बाया एव वपुः न तु शिवस्य निस्पन्दस्य निर्विकारस्य एतं निर्विकारस्य इति एतमर्थ निराकरणमागत सम्मतं दिदर्श इषुः शिवशक्तिमयीं ईश्वरीं स्तुत्वा प्रवणम् उद्यमः प्रथम ऊर्मिरुत्तरो निस्तरंग शिवचित्पयोनिधेः प्रागचित् पद परिग्रहात् तव व्योमनीश्वरि तनुर्महोदयः। हे निस्तरंग शिव रूपी चिदात्मकस्य अम्भुनिधेः यः प्रथम ऊर्मिः अर्थात इच्छात्मिका प्राग अचित परिग्रहात् तव यः व्योमनी हे तव तनुः तस्य महोदयः यः अचित पद परिग्रहात् पूर्वं यः भवति तस्य अर्थात स प्रथमः ऊर्मिः तरंगः इच्छाया प्रथम स्पन्दत्वं प्रशांत चिद्रूपो यः पयोनिधि यः प्रथम स्पन्दः स आद्य स्पन्दः इच्छाशक्ति रूपः इत्यस्य अन्वयः भवति। स प्रथम उद्यमः भवति। अत्र मालिनी विजयोत्तरे अत्र तृतीयाधिकारे लिखितं या सा शक्तिर्जगद्धातुः कथिता समवायिनी इच्छात्वं तस्य सा देवी सशिक्षोः प्रतिपद्यते सा देवी सशिक्षोः जगद्धातुः सशिक्षोः जगद्धातुः सा इच्छा देवी इति प्रतिपद्यते।
ज्ञानशक्ति क्रियाशक्त्योः स्वरूपमपि तत्रैव अर्थात् मालिनी विजयी एका सैकापि सत् अनेकत्वं तथा गच्छति तत्शृणु यथा गच्छति तत्शृणु एवमेतदिति ज्ञेयं नान्यथेति सुनिश्चितम् ज्ञापयन्ति जगद्यत्र ज्ञानशक्तिर्निगद्यते एवं भूतमिदं वस्तु भवतु इति यदा पुनः जाता तदेव तद्वत् कुर्वती अत्र क्रियोच्यते सा एव इच्छाशक्तिः कर्तृत्वादि जगत तद्वत् जगत कुर्वती अर्थात जगत एवं भूतं वस्तु भवतु इति तदा पुनः इच्छाया प्रथमा त्रुटिः भवति तदानीं तदनन्तरं क्रिया भवति सा जगतः कर्तृत्वं जगत इच्छायाः अनन्तरं क्रियाशक्तिः कथम् उत्पद्यते कथं जायते इत्यस्य विवरणम् अस्ति एवं भूतमिदं वस्तु भवतु इति तदा पुनः जाता तदेव तद्वत् कुर्वती इत्यत्र क्रिया उच्यते आदौ इच्छा भवति ज्ञानजन्या भवेत् इच्छाजन्या क्रिया भवेत् इच्छाजन्या क्रिया भवेत् ज्ञानजन्या भवेत् इच्छाजन्या क्रिया भवेत् इति उक्त्या ये सर्वेभ्यः श्रूयते किम्? जी श्रूयते मन्दं श्रूयते अच्छा मन्दः भवतु अस्मिन् श्लोके उत्तरार्धे किं भवति ज्ञानस्य इच्छा मालिनी विजयस्य उदाहरणम् आसीत् चिदाकाशे उदीयमानो व्योमनि चिदाकाशे उत्तरो द्वितीया ऊर्मिः प्रथमा ऊर्मिः इच्छाया द्वितीया ऊर्मिः क्रियायाः द्वितीया ऊर्मिः भवति क्रियायाः अथेदानीं या चित् गगनचर्याद्यस्वन्दरूपा एषणा शक्तिः अर्थात् इच्छाशक्तिः सा ज्ञानशक्तिः समुत्पादानन्तरं क्रियाशक्त्या तत्तदार्थाकारेण प्रसारिता सती इन्द्रियगोचरत्वमापन्ना वाग्व्यवहारगोचरा भवति इति इममर्थम् आगमसम्मतं प्रदर्शयन् एवमर्थाकारेण विविक्तमातृकाशक्तेः स्वयं स्वरूपज्ञापनाय मातरं कार्योपन्यासमुखेन स्तुत्या प्रगुणयति स्फारिता जनति सेयमेषणा खेचरत्वम् समुपाश्रिता दिशि अक्षचक्रमनुजग्मुषी गवि प्राप्तगोचरपदा भवस्वयं हे जननी भवः अर्थात शिवैव स्वयं भवति स्वयं वा भवति स्फारिता जनती सेयमेषणा सा एव एषणा स्फारिता अर्थात विकासमापन्ना खेचरत्वोपाश्रिता दिशि दिक्षु खेचरत्वं नाम खेषु दिक्षु चर्तुं शीलमस्येति खेचरः तो खेचरत्वम् उपाश्रिताः अक्षचक्र मनुजगमुषी गवि वाची अक्षचक्रम् अनुजग्मुषी ताम अनुवर्तमानाः अनुवर्तयन्ति अनुप्राप्ता सती प्राप्त गोचरपदा भवस्वयं गोचरपदा अर्थात श्रुति गृह्य ग्रहण योग्या वैखरी भवति परिज्ञानस्य उपायान्तरैरशक्यत्वात् वाची प्राप्त गोचरा वाग् व्यवहार विषयत्वं प्राप्ता भवति ये भवति स्वयं इति श्रवणं स्यात् प्राप्त गोचरपदा भवेत् स्वयं इति वा पाठः भवितव्यः एवं सर्वार्थाकारेण विवृत्तेषणारूपा त्वं स्वयं ज्ञाता अवगता भव एवं रूपतया तत्परिज्ञानस्य उपायान्तरैरशक्यत्वात् प्राप्त गोचरपदा भव इति आशिषः प्रार्थना वर्तते आशिषि स्वयं प्राप्त गोचर पदा भव अर्थात तव प्राप्त्यर्थम एक वाचां मातृकाक्षराणां वर्तते कन् अज्ञातार्थे भवति जी कन् प्रत्ययः क प्रत्ययः वा अज्ञातार्थे भवति
अल्पार्थे अल्पा माता मातृका स्वयं पैदा। अच्छा, अल्पा मात्रा। हाँ सर, अल्पार्थे कश्चित् अज्ञातार्थे भी कश्चित् प्रत्ययः भवति। भवतु। हाँ, तत्र एवं अज्ञातार्थे भवति यत् तत्रापि यथा तन् भवति। स्वयं अज्ञातापि अन्यान् ज्ञापयति, अन्यं ज्ञापयति, एवं विधाः ततो वाचां क्वचिदस्याः परमं जगाम। अर्थात स्वयं यदि वाक् स्वात्मानं यदि विवृणुति, वाक् यदि स्वात्मानं ज्ञापयिष्यति, यमे न ये किम् उतो तस्मै तन्वक्ं विसस्री जायेव पत्य उषति सुवासाः। एवं विधा य प्राप्त गोचर पदा स्वयं प्राप्त गोचर गवि प्राप्त गोचर पदा भव, अर्थात स्वयं वैखरी दशां प्रपद्यताम्, वैखरी दशां प्राप्नुहि इत्यस्य सरलो अर्थः। यत्तु द्वैताद्वैत विभाग शून्यं शिवतत्व सामरस्यापन्नं चितिरूपं शक्तितत्वं तन्निरंशं शिवतत्वाद अबहिर्भूतं च तत्तु न वाग व्यवहार गोचरी भूतमितीयमान व्यवहार गोचरीभूतम् इति इमम् आगम संप्रदाय सिद्धमर्थं मातुः परापर विग्रहोपन्यास मुखेन प्रबोधयन् मातरं नुत्या अभिमुखीकरोतु। खेचरी प्रभृति धेनुर्वागस्मानुपसुष्टुतैतु वेदे एवं लिखितम्। जी, धेनुर्वागस्मानुपसुष्टुतैतु, ये धेनुर्वाग वैखरी दशामापन्ना वाग अस्माकं कृते सुखावह भवतु। यद्वा वैखरी वाक् शिवतत्वाद् अवैर्भूतं च तत्तु न वाग्व्यवहार गोचरीभूतम् इति इमम् आगम संप्रदाय सिद्धमर्थम् मातुः परापर विग्रहोपन्यास मुखेन प्रबोधयन् मातरं नत्वा अभिमुखीकरोति। खेचरी प्रभृति यच्चतुष्टयं सांशमम्ब तव तद्बहिर्वपुः यद्वयाद्वय विभागघस्मरं तन्निरंश अबहिर्न वाक्पदम्। खेचरी प्रवृत्ति यच्चतुष्टयम्, अत्र येषां मुद्राः भवन्ति। खेचरी प्रवृत्ति यच्चतुष्टयं सांशमम्ब तव तद्बहिर्वपुः। खेचरी नाम ये दिक्चरी, खेचरी, भूचरी, गोचरी इति येषां यच्चतुष्टयं भवति, सांशमम्ब तव तद्बहिर्वपुः, तत्तव बहिर्वपुः अर्थात तव स्थूलत्वं बहिर्मुखा बहिः अभिव्यक्तं शरीरं वर्तते। यद्वयाद्वय विभागघस्मरं तन्निरंशम् बहिर्न वाक्पदम्। यत् द्वैत विभागम् अद्वय विभागं च यः उभयथा युगपद एव निगिलति, युगपद एव आत्मसात् करोति, द्वयाद्वय विभागघस्मरं तद्निरंशम् अबहिर्न वाक्पदम्। अबहिर्नाम अभ्यन्तरे, न वाक्पदम्। निगद व्याख्यातम्। अतः सांप्रतम चिद्रूपं शिवतत्वम् अकुलं ततो निर्गता चिद्रूपा पंचवृत्ति तनुः। ये निगद व्याख्यातम नाम स्पष्टं भवति। स्पष्टं पूर्वतन श्लोकः। अच्छा, निगद व्याख्या पूर्वमेव प्रोक्तम् अस्य। पुनर्विश्रमम् उपैति इति इमम् आगमवादं मातृस्वरूपोपन्यासमुखेन मातृस्तुति परतया उपन्यस्यति।
चिद्रूपम शेतत्वम अकुलम ततो निर्गता चिद्रूपा पंचवृत्तितनुः शक्तिरखिलं कुलं विश्वं प्रभासयति वृत्तयश्च पंच प्रमाण विपर्य विकल्प निद्रा स्मृति रूपा योगसूत्रोक्तकार लक्षण रूपाः कुल प्रभासनमेव च तस्याः शक्तेः श्रमः समाधौ निद्रायां वा निरोधरूपेण यत्नेन स्वतो वा विश्रमाय शिवतत्वाभिमुखी कुलेन अकुलेन शिवेन संगता कुल प्रभासन रूप व्यापाराद विनिवृत्ता शिवे एव पुनर्विश्रमोपैति इति मम आगमवादं मातृस्वरूपोपन्यासमुखेन मातृस्तुति परतया उपन्यस्यति। तत्र आगम सिद्धांतम एनम आगम सिद्धांतम स्तुतिमिषेण अग्रिमे श्लोके उपन्यस्यति। पंचवृत्ति तनुजंब निर्गता शक्तिरर्पित कुल प्रभासना त्वं शिवादकुलतः समेयुषि तेन तत्र पुनरेषि विश्रमम्। पंचवृत्तिभिः पंचशक्तिभिः अर्पित कुल प्रभासनाः पंचवृत्तितनुः शक्तिस्त्वम् अर्पितं शिवाय दृष्टे समर्पितं कुलस्य प्रभासनं यया सा तथोक्ता भवसि। निद्रादौ तु कुलप्रभासन व्यापाराद् विनिवृत्ता सती त्वं तेन शिवेन समेयुषि संगता सती पुनरपि तत्र शिवे विश्रमं शमपरिहारमेतेषि प्राप्नोषि। अर्थात शिवात् एव शक्ति प्रादुर्भूता तदनन्तरं ये पंचवृत्तितया और शक्ति त्वं शिवात् अकुलतः समय अकुलात् शिवात् त्वं उत्पत्स्यते और तेन तत्र पुनरेषि विश्रमं पुनः विश्रांति स्थानं शिव एव भवति। तत्र विश्रांति स्थानं सहस्रारे भवितव्यम्। अथैदानं प्रमाणादि वृत्तिपंचकं जड़भूतजातं प्रकाशयति तस्यैव गुणभूतं चित्तवृत्तिनिरोधरूपेण योगेन लक्ष्यते। तथा हि यदा वृत्तयः समुदाचरन्ति तदा सकार्याणि पंचभूतानि कुलाख्यानि व्यवहासन्ते। वृत्तिनिरोधे तु अकुलं शिवतत्त्वं चिद्रूपं स्वप्रकाशं प्रकाशते इति कुलस्यैव गुणभूतं वृत्तिपंचकं जडस्य न तु अकुलस्य शिवस्य स्वप्रकाश चिद्रूपत्वेन वृत्त्यनपेक्षणात्। यदा तु तदेव वृत्तिपंचकं सिद्धिसम्पन्नं धर्मिणं सविकल्पं जीवं गोचरयति तदा सिद्धनामकं सम्पद्यते। यदा तु तस्यैव सिद्धस्य धर्मिणो धर्मभूताः सिद्धिर्गोचरयति तदा शक्तिर्नाम लभते। सिद्धयोः सिद्धस्य शक्तयः इत्यागमसम्मतमर्थं विवृण्वन् पंचवृत्तितनुं शक्तिरूपाम् अम्बाम् अज्ञातः नामरूपमहिम प्रकाशेन स्तौति। युक्तितो तव वृत्तिपंचकं पंचभूतगुणवृत्तिरपि वृत्तिलक्ष्यते धर्मवृत्ति कृतसिद्धनामकं धर्मवृत्ति कृत शक्तिनामते। यदानीं धर्मी वृत्तिं करोति धर्मवृत्तिं करोति धर्मः यस्य अस्ति इति धर्मी तदानीं तस्य सिद्ध नाम भवति। यदानीं धर्मवृत्तिं करोति तदानीं ते शक्ति इति नाम भवति। यदि पूर्वतनं यत् अकुलात् शिवात् शक्तिः समूहेषु उदयति पुनः तस्मिन्नेव लयम् एति इत्यस्य एव अग्रे अस्य सम्बन्धः वर्तते। पंचवृत्तितनुं वृत्त्याकारा ये वृत्त्यवच्छिन्न चैतन्यम् अत्र नास्ति। निजी तदेव वृत्तिपंचकं ते धर्मवृत्ति कृत। अच्छा ये तो स्पष्टं वृत्तिपंचकं बहुर्लक्ष्यता। इदानीं वृत्तिपंचकम् इति आगमेषु पंचवृत्त्याः प्रमाणादीनि एव भवन्ति किम्? सांख्यानामेव स्यात्। प्राणवृत्तयः वा योगिनामेव विकल्प प्रमाण विकल्प निद्रा स्मृतयः इति प्रमाण। पंचजनाधिकरणे तु पंचवृत्तयः न भवन्ति किन्तु न प्राणाः एव पंचजनाः सन्ति। पंचजनाः याः पंचजना एव भवन्ति। वृत्तयः पराशक्तिरेव ब्रह्मा विष्णु रुद्रः ईश्वरः सदाशिव इति सिद्धपंचकरूपेण अवस्थिताः। इदमेव सिद्धपंचकागमेषु
पंच ब्रह्म पंचकपदेच्यते। ललिता सहस्रनाम्नि चतुर्थ्यां कलायां पंचप्रेतासना सेवा पंच ब्रह्म स्वरूपिणी चिन्मयी परमानंद विज्ञान घन रूपिणी। निर्विशेषमपि ब्रह्मस्वस्मिन् माया विलासतः ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः इत्याख्या वशतः पंच ब्रह्मरूपेण संस्थिताः। आगमान्तरे आसाम् उद्भवः इदानीं सुप्तप्रबुद्धन्यायेन भवति। तत्र ब्रह्मा विष्णु रुद्र ईश्वर सदाशिवः भगवत्याः ललाट नेत्रलोचनद्वय ललाटात् और नेत्राभ्यां नाभितः हृदयतः वा उत्पद्यन्ते। यथा केनचित् प्रस्तरणे माता बालकान् पंच बालकान् एकस्मिन् एव प्रस्तरणे आच्छाद्य स्वापयति जी। जी तदेव तं प्रस्तरणम् अपाकृत्य ते यथा प्रकटीभवन्ति एवमेव येषां पंचानाम् उत्पत्तिः तन्त्रान्तरे लिख्यते। जी सुनिर्वाणं परम शुद्धं गुरुवक्त्रं तदुच्यते। अस्याम् अवस्थायां मननं न क्रमते अतएव उन्मनि। अतएव स्वच्छन्दतन्त्रे तत्रैव न च कालः कलाश्चत्वारो न तत्त्वं न च देवता। कालः कला न तत्त्वं न च देवता केवल च उन्मन्याः प्रशस्त्यां। सुनिर्वाणं परम शुद्धं गुरुवक्त्रं तदुच्यते। उन्मनी अवस्था पराशक्ति परमं रूपं गुरुवक्त्राख्यं तदुक्तं स्वच्छन्दतन्त्रे। उन्मनी अवस्था एव गुरुवक्त्रं भवति। हरि एव भवति मौनं व्याख्या प्रकटिततमः। गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयः। जी अस्य एकादशकस्य पराशक्तिरूपस्य स्मरणेन परासिद्धिः समवाप्यत इति दर्शयन् मातृस्वरूप महात्म्य प्रकाशनमुखेन मातरं स्तौति। ब्रह्मण प्रवृत्ति सिद्ध पंचकं भारती प्रवृत्ति शक्ति पंचकं। सिद्धा किं शक्ति किम इति स्पष्टं जातम्। जी जी पूर्वोत्तरे श्लोके धर्मिणः सिद्ध इति नाम भवति और धर्मकृत इत्यस्य शक्ति नाम भवति। सिद्ध पंचकम और भारतीय प्रवृत्ति ब्रह्मणा प्रवृत्ति शक्ति पंचकम। भारतीय प्रवृत्ति अत्र येषां शक्तिः किं भवति ब्रह्मणः भारती इत्यादीनां। भारती लक्ष्मी पार्वती ऐश्वरी ईश्वरस्य शक्तिः किं भवति। आसां लक्षणं तु भवति अनादि सिद्ध अनादि प्रबुद्ध नित्य नित्यमलुप्त दृक्शक्ति धाम इत्यादि शक्तयः सन्ति। यत्र महाकविना भारती प्रवृत्ति शक्ति पंचकम् उन्मनीं स्मरति यस्तवाकृतिं सिद्धवर्तमनि जयत्यसौ जनः। यह तव उन्मनीम् आकृतिं स्मरति। उन्मनीम् आकृतिं स्मरति सिद्धवर्तमनि। ये आरोह अवरोह सिद्धानां पद्धतिः सिद्धानां क्रमेण सिद्धानां परंपराया यत् प्राप्यते तत्र यः उन्मनीं भवतीम् उन्मनी रूपं स्मरति स जयत्यसौ जनः। तस्यैव जयकारः स्यात्। जय अर्थात स एव उत्कर्षम् आविष्कुरुते। उत्कर्षेण वर्तते इति पदयोजन। ये स्पष्टं जातम्। जी त्वं प्रकाशयसि यञ्च सृज्यते धर्मि धर्मतरुरर्थ ईश्वरे। यः प्रकाशय्य सत्त्वया कृतः तत्तदाकृतिर्वयि सृष्टिताम्। त्वं प्रकाशयसि यं ससृज्यते। यस्य अत्र यथा सृष्टिर्प्रकाशनम् एव भवति। प्रतिभानम् एव सृष्टिर्भवति। मातुस्तदर्थ प्रकाशकत्व रूप सृष्टत्वोपन्यास मुखेन महात्म्य प्रख्यापन द्वारा मातरं स्तौति। यतो हि स्फुरत्तावादे
प्रकाशनमेव सर्जनं भवति, सृजनं भवति। त्वं प्रकाशयसि यं ससृज्यते धर्मि धर्मतनुरर्थ ईश्वरे यः प्रकाश यः सत्त्वया कृतः तत्तदा कृतरूप इति सृष्टिताम्। अर्थात भगवत्या यम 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 अर्थम भगवती प्रकाशयति स एव सृष्टं भवति, सृज्यते। तस्यैव हे अम्ब त्वं यमर्थं प्रकाशयसि स धर्मतनुरर्थ ईश्वरे अर्थम ईश्वरे दर्पण प्रख्ये चिद्रूपे सृज्यते। अत्र विपरीतं जातम्। तत्र शक्ति मुकुराकृतिः भवति, मुकुरनगरवत् इत्यत्र जी मुकुरनगरवत् मुकुरनगरे भगवती एव मुकुरस्थानीया वर्तते। अत्र टीकाकारेण किमपि विपरीतं यं प्रकाशयसि यं च प्रकाशयसि यं च सृज्यते यं ससृज्यते धर्मतनुरर्थ ईश्वरे धर्मतनुः तनुरर्थ ईश्वरे यः प्रकाशे यः सत्त्वया कृतः तत्तदा कृतिरूप इति सृष्टिताम्। यः प्रकाश जातं संपूर्णं सत्त्वया कृतः तत्तदा कृति तत्प्रकाशाकृतिः स सृष्टिताम्। अर्थात् प्रपञ्चाकारेण सृष्ट्याकारेण स्फुरति। कथं सृज्यते इत्यपेक्षायामः टीकाकर्तुः एवम् अनुदितं यत् हे अम्ब त्वं यमर्थं प्रकाशयसि स धर्मतनुरर्थम् ईश्वरे दर्पणप्रख्ये चिद्रूपे सृज्यते। किन्तु अत्र श्लोकादपि तथैव भाति। त्वं प्रकाशयसि इत्यनेन प्रकाशरूपता एव ईश्वरे इति ईश्वरे धर्मतनु अर्थ ईश्वरे इति। अतः विमर्शः ईश्वरस्य प्रकाशः भगवत्याः इति व्यत्ययः श्लोके एव दृश्यते। श्लोके दर्पण प्रख्याः क्वचित् भवति किम्? नहीं, त्वं प्रकाशयसि इति शब्दादेव प्रकाशरूपता मातुः प्रकाशनमेव तावत् वर्तते, प्रकाशनमेव वर्तते। दर्पण प्रख्ये चिद्रूपे सृज्यते अर्थात् अपि च यः प्रकाशयः सा त्वया कृतः। कथं सृज्यते इत्यपेक्षायामः यः अर्थे प्रकाशस्त्वया कृतः स प्रकाशस्तत्तदाकृतिः तत्तदाकारणतां मोगदः सन् सृष्टितां सृज्यत इति कर्मव्युत्पत्त्या सृष्टिकर्मतां सृज्यमानताम् उपैति इत्यर्थः। अत्र त्वयि विमर्शरूपिण्याः इति संगतिः न लभते, न भवति। त्वयि ईश्वरे निर्विषय संप्रति प्रलये निर्विषय चिद्रूपं महाकाली स्वरूपम् उपन्यस्यन् मातरं स्तौति। प्रलये किं भवति? सृष्टि ये अस्य यदि कस्मैचित् एतत् पुरा द्वादशधा भगवत्याः द्वादशाकृतिः प्रोक्तं पुरा तस्मिन्नेव सृष्टिकाली स्थितिकाली संहारकाली स्थितिसंहारकाली द्वादश पर्यायाः भवन्ति। इदानीं निर्विषयचिद्रूपं प्रलये किं भवति तम् उपन्यस्यन् स्तौति। त्वं हि चित्तनुरतो न चित्तता स्वेन ते विषयचित्ततां विना शिष्यसे यदि विनार्धमण्डलं सर्गसीमनि कुतोऽस्ति चित्तता। चित्तता न भवति। चितिरेव चैतन्यपदादवरूढा चित्तं त्वं हि चित्ततनुरतो न चित्तता स्वेन ते विषयचित्ततां विना त्वं चित्ततनुः परमार्थतश्चिद्रूपा हि वर्तसे अतो न चित्तता। पृथक् त्वयि चित्तता न भवितव्या। स्वेन ते विषयचित्ततां विना ते विषयचित्ततां विना एव विना तव विकृतिरूपा ये विषयास्तेषां या चित्तता चित्तगोचरता दृश्यत्वं भवति तां विना
ते स्वेन स्वकीयेन प्रकाशचिद्रूपेण चित्तता चित्तगोचरता न भवति। अर्थात तुम स्वरजतो स्वयं ही चित्तरूपा। शिष्य से बिना शिष्य से यदि विनार्थमण्डलम एतावता जातुम जी स्पष्टं जातुम न वा? जी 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 चितिरेव चैतन्य पदात् अवरूढ़ा चित्तम इति संज्ञा भवति। अर्थात पृथक चित्तम न भवति, चितिरेव चेतन पदात् जी जी अवरूढ़ा जी चित्तम भवति। अस्यैव तत्र किंचित् सूत्रं वर्तते। जी त्वं हि चित्तरनुतो न चित्तता स्वेन ते विषय चित्ततां विना शिष्यसे यदि विनार्थमण्डलं सर्गसीमनि कुतोऽस्ति चित्तता। यदि स्वप्रकाश चिद्रूपाया तव स्विकार विषय संबंधे नैव चित्तवृत्ति विषयता दृश्यत्व रूपा न तो स्वतः इति। स्विकार विषय संबंधे नैव चित्तवृत्ति विषयता दृश्य रूपा न तो स्वतः। एतदेव उपादयन् मातुः प्रलयकालिकं रूपं वर्णयति शिष्यसा। शिष्यसे इति सर्गसीमनि प्रलये प्रलयात् प्रागेव सर्गप्रवृत्तिरिति भावः। त्वं यदि अर्थमण्डलं विना विषयसमूहं विना शिष्यसे अवशिष्टा भवसि तदा चित्ताभावात् कुतस्तव चित्तगोचरता अस्ति। तदानीं चित्ताभावात् तव चित्तगोचरता नास्ति इति प्रसिद्धमेव। अतः सर्गे या तव चित्तगोचरता सा विषय संबंध कृतैव न तो स्वरूपता इति भावः। जी सम्यक्। न चित्तावासनैव विचित्रं जगत् सृजति। चितिशक्तिस्तु असंगा विचित्रार्थ संबंध विरहिणी कथं विचित्रं जगत् सृक्षति। यदि चित्तमेव नास्ति और चित्ते असति वासनादयः चित्तेषु चित्तान् अवलम्ब्य तिष्ठन्ति। यदि चित्तमेव नास्ति तर्हि चितिशक्तिस्तु असंगा विचित्रार्थ संबंध विरहिणी कथं विचित्रं जगत् सृक्षति इत्येवम् 49 पत्योक्तं मातुः जगत् सृष्टत्वम् आक्षिप्य वासनायाः कथंचित् मानस सृष्टत्व संभवेपि न बाह्य जगत् सृष्टत्वं संभवति वैजात्यात्। किंच बाह्यार्थाभावे ऐन्द्रियक तदनुभवाभावेपि च वासनाया एव न संभवतः। अतः शक्तिलक्षण बाह्याभ्यंतर जगत् परिपूर्ण विग्रह चितिरेव बाह्याभ्यंतरो भयवस्तु प्रसूः इति समाधातुं विश्वजननीत्वेन चितिशक्ति रूपम्बायाम् अम्बां स्तौति। न त्वयि चित्तादिराहित्ये तव चित्तादिराहित्ये त्वमेव चित्त इति रूपेण वर्तमाना वासना वैचित्र्य वासना तो चित्ते भवन्ति। वासनाया भावे जगद्वैचित्र्यं कथं सृष्टम् इति शंकाम् इति शंकाम् उत्थाप्य इदानीं स्तुतिमिषेण तामेव समादधाति। वासना च न विचित्रा पदं तत्प्रसूति त्वमिह केवलैव चेत् शक्तिलक्षण जगद्भृतोदरी मानसेन्द्रियक वस्तुसूरसि। वासना च न विचित्रता पदं तत्प्रसूः त्वमिह केवलैव चेत्। यह जगति त्वं केवलमेव जगत् संबंधरहितेव चेत् वर्तसे तदा विचित्रता पदं विचित्रतायाः पदमाश्रयः वासना च तु न तत्प्रसूस्तस्य जगतो जनिका नास्ति। अर्थात ये जगतः मातुः विश्वजननी त्वं चितिशक्ति रूपिण्याः मातुरेव भवति न तु चित्तस्य अंतर्वर्तिनः चित्तांतर्वर्ती वासनानाम् इति यावत् अनेन प्रोक्तं भवति। अतः शक्तिलक्षण जगद्भृतोदरी शक्तिलक्षणेन शक्तिस्वरूपेण सूक्ष्मेण जगता भृतं पूर्णमुदरम् अति यस्याः सा तथोक्ता। शक्तिलक्षण जगद्भृतोदरी मानसेन्द्रियक वस्तुसूरसि।
मानसे मानसीय इन्द्रियक वस्तूनां जनयित्री अपि भवति। कथं भवान् भवति एव जगत्री यतो हि शक्तिलक्षण जगत् भृतोदरी जगतः भृतं पूर्णम् उदरं यस्याः सा तथोक्ता। शक्तिलक्षणेन शक्तिस्वरूपेण यस्याः उदरे जगत् संभृतम् अस्ति ब्रह्माण्ड भाण्डोदरी इत्यादिवत्। अस्य अर्थः स्पष्टं जातम्? जी प्रसवित्री आसीत् समनन्तरमध्ये मनसेन्द्रियकवस्तुषु मानस ऐन्द्रियकवस्तुः इति चतुर्थपादेन बाह्याभ्यन्तरवस्तुप्रसूः त्वं जगन्मातुरुक्तम्। त्वं प्रकाशयसि यं च सृज्यति इत्यनेन पद्येन चितिशक्तिकर्तृका प्रकाशनरूपा वस्तुसृष्टिरुक्ता। तत् कथमिति प्रकाशनक्रिया इति कर्तव्यताकाङ्क्षायां उपपादयितुम् आह। मानसेन्द्रिय वस्तुषुरसि मानसैः इन्द्रियैः किं मनसिजासु बहिः प्रसरासु च मनसिजासु बहिः प्रसरासु च या काचन वस्तूनि उपलभ्यन्ते मनः इन्द्रियान् आदाय एभ्यश्च यत्किमपि सूयते अर्थात् प्रतीयते अत्र प्रकाशकत्वात् प्रकाशनमेव सृष्टिति प्रोक्तं तत्तेन यत्किमपि प्रतीयते तदेव प्रतीति समकालिका सृष्टिः भवति। स्मृतावादेपि एवमेव भवति। चितिशक्तिकर्तृका प्रकाशनरूपा वस्तुसृष्टिरुक्ता तत् कथमिति प्रकाशनक्रिया इति कर्तव्यताकाङ्क्षायाम् उपवादयितुम् आह। सार्वकालिकमिदं जगत्त्वया भास्यते विधृत शब्द रूपया आंतरम जननी बुद्धिदर्पणे बाह्यमद्यतन अक्षरूपया। सार्वकालिकम जगत अर्थात त्रिकालांतरवर्ती जगत त्वया भास्यते विधृत शब्द रूपया वैखरी इत्यादि शब्द रूपया आंतरम जननी बुद्धिदर्पणे। सार्वकालिकम जगत इत्यनेन मन्ये वैखरी इत्यस्य वैखरी इति जगत्पदे निर्दिश्यते। शब्दरूपया विधृत वैखरी शब्दरूपया त्वया परमार्थता परावाग्रूपया भास्यते। आंतरम जननी बुद्धिदर्पणे क्व भास्यते? बुद्धिदर्पणे। शब्दस्य परोक्षापरोक्ष सार्वकालिक वस्तुनो वासनारूपेण बुद्धौ स्थितस्य परोक्षरूपेण बोधकत्वात्। स्पष्टम्? परोक्षापरोक्ष सार्वकालिक वस्तुनो वासनारूपेण बुद्धौ स्थितस्य परोक्षरूपेण बोधकत्वात् सर्वं को भासते? बुद्धिदर्पणे भासते। बाह्यमद्यतनम् अक्षरूपया अद्यतनं वर्तमानं बाह्यं तु अक्षरूपया इन्द्रियरूपया त्वया भास्यत इत्यर्थः। अद्यतनं वर्तमानं बाह्यं तु अक्षरूपया त्वया भास्यते। सम्प्रति यावत् पुरुषस्य शान्तता आख्या सप्तमी प्रान्तभूमिर्नोदयति तावदेव द्वैतविमर्शः उत्पन्नायां तस्यां भूमिकायां तस्यां भूमौ अद्वयविमर्श एव इत्यागमाविरुद्धं योगसम्मतमर्थं प्रदर्शयन् प्रज्ञारूपं सप्तभूमिकारूपताम् अम्बिकां प्रस्तौति। यावदम्ब पुरुषस्य शांतता सप्तमी सकल भाववर्तिनः यावदद्वय विमर्श भिन्नता सार्वकाल कालिक विमर्श भाविता। ये पूरा भावना करणाधिक्यम् इति यत् शिवसूत्रे शिव दृष्टौ अस्माभिः प्रोक्तम् अस्माभिः पठितम् तदत्र अस्य कियत्कालं यत् भावनायाः कियत्कालं कर्तव्यता भवति। यावदम्ब पुरुषस्य शांतता यावद् पुरुषः सप्तमी सकल भावनावर्तिनीं भूमिं न प्राप्नोति यावदद्वय विमर्श भिन्नता यावदद्वय विमर्श रूपः तस्य शांतता रूपिणी सप्तम भूमिकायां यावत् न भवति
जी सार्वकालिक विमर्श भावना तावतीव सकल भावनावर्तिनो व्यापकत्वात् तावतीव सर्व द्वैत विमर्शेन भाविता संपादिता। यतो हि भावना कर्ता भावना येषां मते भावना नैव भवति, भावनायाः कृतेपि कश्चित् द्वैताग्रहः भवति एव। येन दृष्टः परब्रह्म सोऽहमस्मि इति चिन्तयेत्, निश्चिन्तः किं चिन्तयति द्वितीयं यो न पश्यति। यावत् द्वैताग्रहः भवति तावत् तन्निरासाय एव भावनादिकं क्रियते। विवेकचूडामण्यां ब्रह्मतत्त्वमसि भावयात्मनि इति लिखितं न वा? जी विवेकचूडामण्यां जी जी ब्रह्मतत्त्वमसि भावयात्मनि एकं सूक्तं वर्तते अध्याये। ब्रह्मतत्त्वमसि भावयात्मनि तत्र भावना अपि मन्दमध्यानाधिकाराय। तावत् यावत् सप्तमी शांताख्या शांतताख्या भूमिः न प्राप्यते तावत् भावनायाः अवश्य कर्तव्यतां भवति। सप्तभूमयस्त तस्य सप्तधा प्रान्तभूमिः प्रज्ञा। प्रज्ञा जी रूपाया सप्तभूमिकायाः प्रज्ञा रूपाया शक्तित्वं तु शक्तिरूपवृत्तिपञ्चकान्तर्गतत्वेन बोध्यम्। अथ इदानीं चिज्जडयोर्व्युत्थाने सहोपलभ्यमानयोः समाधौ वृत्तिरोधेन जडाकृति निराकृतौ सत्यां स्वतः सकृद्विभाताया चितिः सा मातुः परमं स्वरूपम् इति निर्विशेष स्वरूप प्रदर्शन मुखेन मातरं स्तौति। अथ इदानीं चिज्जडयोः यस्य अनुवादक महाभागाः किम् येषाम् अवच्छेदवादिनः प्रतीयन्ते। चिज्जडयोर्व्युत्थाने सहोपलभ्यमानयोः समाधौ वृत्तिनिरोधेन जडाकृतिनिराकृतौ सत्यां स्वतः सकृद्विभाताया चितिः सा मातुः परमं स्वरूपम् इति निर्विशेष रूप प्रदर्शन मुखेन इदानीम् अग्रिमः श्लोकः प्रवर्तते। अम्ब तज्जडमुशन्ति वेदिभिर्यद्गुणैः स्फुरदपूयते क्रमात् चित्तदाकृतिनिराकृति स्वतो भातिया सकृदसौ त्वमेव सा। भेदिभिः यद्गुणैः क्रमात् स्फुरत् अपूह्यते तत् जडं मुशन्ति इच्छन्ति। परस्परं व्यावृत्तैरसमानाधिकरण्यैः गुणैश्चित्या सह व्युत्थाने स्फुरन् क्रमात् चित्तवृत्तिनिरोधक्रमात् चित्तः अपूह्यते निरस्यते। यातुवसौ तदाकृतिर्निराकृतिः तदाकृतिर्जडाकृतिर्निराकृतिनिरासो तदाकृतिर्निराकृतिः तदाकृतिर्जडाकृतिर्निराकृतिनिरासो यस्या सा तथोक्ता इति पंचम्यर्थे बहुव्रीहि निरस्तजडाकृतिरूपा इति यावत् चित् स्वतः सकृत् विभाति सदैव भाति सा चित् त्वमेव इति। सकृत् विभातो ये वैष ब्रह्मलोकः सकृत् विभातः सदा विभातः सदैकरूपस्वेन रूपेण एष ब्रह्मलोकः। सकृद्दिवा हि वास्मयी भवति भाष्यकृता ब्रह्मविदेकस्मै सकृद्दिवा हैव सदैवाहर्भवति स्वयं ज्योतिष्वात् इत्यप्युक्तम्। गौड़पादम अन्य वेदांत भागस्तु स्पष्टं भवतां कृते। जी रामसलाई जी जी सर्वदा यत्र वेदान्तपरकः भागः इत्यनि निमिषदा उपनिषदे लिखितं केन उपनिषदे सकृत् विभातोऽयमात्मा इत्यादिवत् अत्र सकृत् स्वतो भाति या सकृदसौ त्वमेव सा अर्थात त्वमेव सकृत् या सकृत् विभाति सा त्वमेव अन्यः कश्चित् नास्ति। जीव इत्यादि जीव ज्योति इत्यादिकं नास्ति। धातु स्वभावतः सकृत विभादो ये वेश धर्मो धातु स्वभावतः मांडुक्य अलाद शांति प्रकरणे एष एवं लक्षण आत्मख्यातो धर्मो
धातृस्वभावो धातुस्वभावो वस्तुस्वभावतः सकृद्विभातः सदैव विभात इत्येतत्। सकृद्विभातः सदैव विभातः, सकृद्विभातः यतो हि सकृद्विभातः सकृदेव विभातः असकृद्विभातः सदैव विभातः इत्येव अर्थः भवति। त्वमेव उक्तमेव अर्थं स्वोपपत्तिभङ्ग्यन्तरिणाः जाड्यमम्ब जगतो निसर्गतो यत्परामृशति भाति भेदतः त्वं तु जाड्यपरिपन्थिनी स्मृता या विभासि सकृदर्थमण्डले। जगतः निसर्गतो जाड्यम परा यत्परा प्रवृत्ति भाति भेदतः, परा प्रवृत्ति यत् चमत्कार यत् अस्मात् कारणात् परावृत्ति जगत भेदतो अभेदेन भाति ततो जडम् इति शेषः। त्वं तु जाड्यपरिपन्थिनी स्मृता या विभासि सकृदर्थमण्डले। त्वं जाड्यपरिपन्थिनी अर्थात चैतन्यस्य जाड्य प्रतियोगित्वं भवति। स्वसिद्धये तस्य स्वप्रकाश चिद्रूपत्वाभ्युपगमात् इति भावः। या सकृदर्थमण्डले अर्थमण्डले या सकृद विभाति अर्थानां मण्डले ये शब्दस्य या विभासि सकृदर्थमण्डले अथ जाड्यम् इति मन्ये अर्थ इत्यस्य विपेक्षया भविष्यति। अर्थप्रकाशे स्यात्। अर्थप्रकाशे सकृद विभासि तदा विभासि सदा विभासि अतो जाड्य परिबन्धित्वात् त्वं न जड़ किन्तु अद्वितीय स्वप्रकाशचिद्रूपा इति भावः। जाड्यं जगतो नैसर्गिको धर्मः तदुपादानभूता चितिशक्तिस्तु जाड्यपरिपन्थिनी इत्युक्तं पञ्चपञ्चाशत्तमे श्लोके। तदुपपादयितुं तयोः स्वरूपभेदं दर्शयति। विश्वमेतदितीयाहमित्यसौ नामरूपविरहेण निश्चिता सा त्वमम्ब न विभर्षि भास्यतां भात्मनो यदसि धर्म ईक्षितुः। विश्वमेतदिति या अहमित्यसौ नामरूपविरहेण निश्चिता। ये नाम रूप इति नाम अस्ति भाति किं भवति अस्ति भाति प्रियं नाम रूप चेत्यं सा त्वमम्ब न विभर्षि भास्यतां भात्मनो यदसि धर्म ईशितुः। हे अम्ब या त्वं विश्वमेतदि विश्वं नामरूपवदिति अहं चितिशक्तिस्तु नामरूपविरहेण असाव इति तदभिन्नेन निश्चिता निश्चयवती। सा त्वं नामरूपविरहेण नामरूपविरहात् अजड़ा भास्यतां न विभर्षित। यतो हि नामरूपात् परतरा अस्ति भाति प्रियरूपिण्या भवत्याः नामरूपविरहेण या भवति विश्वाद्याकारेण अहमित्याकारेण या विभर्षि सा त्वं तेनैव भवतां किम् अजड़ा भास्यतां न विभर्षि किंतु स्वप्रकाश भारूपा एव। चितिशक्तिर्भारूपत्वं तुर्यपदेन उपपादयति भात्मना। यद् यस्मात् कारणात् भात्मनः स्वप्रकाश भारूपस्य ईशितुः परमेश्वरस्य त्वं शक्तिरूपो धर्मः असि। यतो हि न हि धर्मी धर्माद् व्यतिरिच्यते न हि वह्निरौष्ण्य प्रकाशाभ्यां व्यतिरिच्यते इति भात्मना ईशितुर्धर्मरूपा शक्तिरपि भात्मिकैव इति परिपन्थित्वं भासकत्वं भास्यत्वाभावो जडत्वाभावश्च युक्त एव इति भावः। सम्प्रति ईश्वरे स्थितस्य जगतः स्वरूपेण निनिरुक्तिकत्वे जडत्वे भास्यत्वे च सति अपि चिद्रूपेण कारणात्मना भारूपत्वं सत्वेन निर्वाच्यत्वम् अजडत्वं चेति युग्मेन प्रतिपादयन्नाह। श्वः अस्य एवं तत्र किञ्चित् भेद्यते। मम सार्धपञ्चवादने एका कक्षा वर्तते अद्य।
प्रतिदिनं श्वः प्रतिदिनं भवति अच्छा 5:30 एका कक्षा भवति। अच्छा तत्पूर्वम् अहं गच्छामि तत्र कक्षां आं समाप्य। शोभनम् अस्माभिः ततः इदाद्य कश्चित् विलम्बः जातः, किञ्चित् जी विलम्बः जातः, तो ततः पूर्वमेव समापयिष्यामि। क्वचित् जी। गम्यते यद्वा स्वगृहे एव नहीं, पाठ्यते स्वगृहे एव या पाठ्यते? नहीं, जी जी पठ्यते, अच्छा न पाठ्यते। तत्र अस्माकं गुरुपुत्राः पाठयन्ति किमपि शाङ्करप्रकरणग्रन्थावलीम् आङ्ग्लमाध्यमेन पाठयन्ति। किञ्चित् आङ्ग्ल अभ्यासोऽपि स्यात्, श्रुत्वा श्रुत्वा श्रवणसंस्कारः स्यात् इति। एवं हाँ हाँ शोभनं शोभनं। किं ये ऑनलाइन पाठयन्ति क्वचित् दिलिकायामेव आन्लैन् भवान् आन्लैन् जी जी आन्लैन् एकवारं पाठयन्ति। मम एकवारं हाँ शोभनम् अच्छा शोभनं शोभनं। ततः पूर्वमेव ये तान् सूच्यताम् अहमपि कदाचित् श्रोतुम् इच्छामि। जी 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 ओम् ओम्। स्वकीयं पाठं सार्धपञ्चवादनात् पूर्वमेव समाप्य जी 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 पश्चात् भवतां पाठं श्रोष्यामः। जी। कः प्रकरणः चलति, किं प्रकरणं चलति? प्रायः तत् बहुवारं तैः उक्तम् आगच्छतु इति, मया न गतं। मया चिन्त्यते श्वः आरभ्य एव गच्छामि इति। एतावता किं प्रचलति इति न ज्ञायते। श्वः आरभ्य एव ओ शुश्रूषा अच्छा वर्तते। दिल्लिकायामेव क्वचित् भवति इति। मुम्बै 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 तो ऑनलाइन द्वारा ऑनलाइन भवति। जी आन्लैन्। अच्छा यदि येषां काचित् आपत्तिः न स्यात् भवतां मां जानन्ति भवतां गुरुपुत्रः? हा तर्हि आगताः सन्ति एकवारं सिविल् लैन्स् यदा उपरि तले आसीत्। कथिताम् इदानीम् अत्र आगमशास्त्रस्य अध्ययनं भवति। जी जी यदि कदाचित् सम्पूर्णं श्रोतुं न शक्ष्यामः, जी पूजादविलम्बः जायते, क्वचित् जी कदाचित् जी श्रोष्यामः। जी जी जी। आङ्ग्लभाषा मया सम्यक् अधिगम्यते। नहीं, मया अध्येतव्या अस्ति इति कृत्वा किञ्चित् श्रवणेन तत् अभ्यासः भवति, प्राक्टीस् भवति। तत्र विषयज्ञानं पूर्वमेव अस्ति, केवलं भाषाज्ञानम् इति कृत्वा सौकर्यं स्यात्। अच्छा इमे केवलम् आङ्ग्लभाषाम् एव प्रयुञ्जन्ति, संस्कृतम् अपि वा? इदानीं तत्र श्रोतारः तादृशाः सन्ति, अच्छा अच्छा अतः। ओ अच्छा ये डायरेक्ट् ततः प्रसारणम् इव भवति। जी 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 शोभनं शोभनं। कदाचित् एकद्विवारं जी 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 तत् केवलं तस्य प्रायः उपदेशसाहस्री आदिप्राधान्यायेन। चलति इदानीम्। उपदेशसाहस्री अच्छा प्रायः चलति। अच्छा उपदेशशास्त्री शोभनम्। उपदेशशास्त्र्याम् अतीव प्रणम्यम्। नारायण नारायण नारायण। श्वतः पूर्वमेव समापयिष्यामः जी जी और